श्रीनागपञ्चमी स्तोत्रम्। सर्वे नागाः प्रियतां वे ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा ये सरस्वतीगामिनः, ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां, सायंकाले पठे नित्यं प्रातःकाले विशेषतः। तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां वे ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा ये सरस्वतीगामिनः, ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां, सायंकाले पठे नित्यं प्रातःकाले विशेषतः। तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां वे ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा ये सरस्वतीगामिनः, ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां, सायंकाले पठे नित्यं प्रातःकाले विशेषतः। तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां वे ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा ये सरस्वतीगामिनः, ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां, सायंकाले पठे नित्यं प्रातःकाले विशेषतः। तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां वे ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा ये सरस्वतीगामिनः, ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां, सायंकाले पठे नित्यं प्रातःकाले विशेषतः। तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां वे ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा ये सरस्वतीगामिनः, ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां, सायंकाले पठे नित्यं प्रातःकाले विशेषतः। तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां वे ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा ये सरस्वतीगामिनः, ये च वापि तङ्गेषु
तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रीयतां वे ये केचित् पृथ्वीतले ये च हेरीमरीचिस्ता येऽन्तरे दिवि संस्थिता ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रीयतां वे ये केचित् पृथ्वीतले ये च हेरीमरीचिस्ता येऽन्तरे दिवि संस्थिता ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रीयतां वे ये केचित् पृथ्वीतले ये च हेरीमरीचिस्ता येऽन्तरे दिवि संस्थिता ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रीयतां वे ये केचित् पृथ्वीतले ये च हेरीमरीचिस्ता येऽन्तरे दिवि संस्थिता ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रीयतां वे ये केचित् पृथ्वीतले ये च हेरीमरीचिस्ता येऽन्तरे दिवि संस्थिता ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रीयतां वे ये केचित् पृथ्वीतले ये च हेरीमरीचिस्ता येऽन्तरे दिवि संस्थिता ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापि तङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं
प्रातःकाले विशेषतः तस्य विस्भयं नास्ति, सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां मे, ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता, येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा, ये सरस्वतीगामिनः, ये च वापि तङ्गेषु, तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं, पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं, तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं, प्रातःकाले विशेषतः तस्य विस्भयं नास्ति, सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां मे, ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता, येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा, ये सरस्वतीगामिनः, ये च वापि तङ्गेषु, तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं, पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं, तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं, प्रातःकाले विशेषतः तस्य विस्भयं नास्ति, सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां मे, ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता, येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा, ये सरस्वतीगामिनः, ये च वापि तङ्गेषु, तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं, पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं, तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं, प्रातःकाले विशेषतः तस्य विस्भयं नास्ति, सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां मे, ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता, येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा, ये सरस्वतीगामिनः, ये च वापि तङ्गेषु, तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं, पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं, तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं, प्रातःकाले विशेषतः तस्य विस्भयं नास्ति, सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां मे, ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता, येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा, ये सरस्वतीगामिनः, ये च वापि तङ्गेषु, तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं, पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं, तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं, प्रातःकाले विशेषतः तस्य विस्भयं नास्ति, सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां मे, ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता, येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा, ये सरस्वतीगामिनः, ये च वापि तङ्गेषु, तेषु सर्वेषु वै नमः। अनन्तं वासुकिं शेषं, पद्मनाभं च कम्बलं, शङ्खपालं धृतराष्ट्रं, तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं, प्रातःकाले विशेषतः तस्य विस्भयं नास्ति, सर्वत्र विजयी भवेत्। सर्वे नागाः प्रियतां मे, ये केचित् पृथ्वीतले, ये च हेरिमरीचिस्ता, येऽन्तरे दिवि संस्थिता, ये नदीषु महानागा, ये सरस्वतीगामिनः,
ये च वापीतङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। सर्वे नागाः प्रीयतां वे ये केचित् पृथ्वीतले ये च हेरिमरीचिस्ता येऽन्तरे दिवि संस्थिता ये नदीषु महानागा ये सरस्वतीगामिनः ये च वापीतङ्गेषु तेषु सर्वेषु वै नमः। अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायंकाले पठे नित्यं प्रातःकाले विशेषतः तस्य विस्भयं नास्ति सर्वत्र विजयी भवेत्। इति श्री नागस्तोत्रं सम्पूर्णम्।